हातरडी पुढे चालू. ओम गुरुर् ब्रह्मा गुरुविष्णू गुरुरेव महेश्वरः गुरुरेव परम ब्रह्मा तस्मै श्री गुरवे नमः. अखंड मंडलाकारं व्याप्तं येन चराचरं तत्पदं दर्शितं येन तस्मै श्री गुरवे नमः. आव्यवस्थापने पूजन ध्यामि तद नमस्कार करोमि. अत्र पुढे चालू. ओम अग्निर्ज्योतिर्ज्योतिरग्नि स्वाहा, सूर्य ज्योतिर्ज्योतिर सूर्य स्वाहा, अग्निर्वर्च ज्योतिर्वर्च स्वाहा, सूर्य वर्च ज्योतिर्वर्च स्वाहा, ज्योति सूर्य सूर्य ज्योति स्वाहा. ओम ज्योति पुरुषाय नमः. आव्यवस्थापने पूजन ध्यामि यामि गन्ध पुष्पाणि समर्पयामि तद नमस्कार करोमि. हात ओम नमस्कार नमः उच्चारण कर. ओम सिद्धि सदाशिव नमः, गणाधिपतये नमः. ओम लक्ष्मीनारायणभ्यो नमः. ओम उमामहेश्वराभ्यो नमः. ओम वाणी हिरण्यगर्भेभ्यो नमः.